धिन्वमवसे होमहे भयम् भूखानो यथा वेद सामसुवृद्धे नः पूखा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मरुतः प्रश्निमातरः सुपञ्जावानो विदर्भे कुजगमयः अग्निजिह्वा मनवः सूरचक्षियङ्गे स्तुष्टुवा गोंसस्तनोभिर्व्यसेमहि देवहितञ्जरा ॐ माधवाय नमः स्वाहा ॐ नारायणाय नमः आनो भद्राः क्रतवो झन्तो विश्वतो दब्दासो अपरीतास उर्विदा सीतारो दिवे दिवे देवानां भद्रासो मतिर्जूयतान् देवैर्द्यौरदितिरन्तरिक्षमदि जना अदितिर्जातमदितिर्जनित्वम् द्योः शान्तिरन्तो शान्तिः शान्तिरेव शान्तिः वसविदुर्दुरितानि पराशुभा जलभद्रं तन्न आशुभा श्रीमन्महागणाधिपतये नमः ओम इष्टकामेभ्यो नमः ओम सनकादिमुनिभ्यो नमः ओम भूतादि षड्विनायकेभ्यो नमः ओम अर्यमादिपितृभ्यो नमः ओम गौर्यादि मातृमण्डलदेवताभ्यो नमः ओम ऐरावतादिदिग्गजेभ्यो नमः ओम भवादिकर्णेभ्यो नमः ओम कृतादि युगेभ्यो नमः ओम वसंतादि ऋतुभ्यो नमः एतत्कर्म प्रधान देवताभ्यो नमः निर्विघ्नम् अस्तु दीर्घमायुरस्तु इति भवन्तो ब्रुवन्तो अस्तु पुण्यं पुण्यां दीर्घमायुरस्तु कपिलो गजकर्णक लम्बोदरश्च विकटो विघ्ननाशो विनायकः वदनं ध्याये सर्वविघ्नोपशान्तये अभिप्सितार्थसिद्ध्यर्थं पूजितो यसुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलायतनो हरिः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः विश्वेशं माधवं ढुण्ढिं दण्डपाणिं च भैरवम् वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकाम् सर्वेष्वारब्धकार्येषु त्रयस्त्रिभुवनेश्वरा देवादिसन्तु न सिद्धिं ब्रह्मेशा न जनार्दन विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यार्थसिद्धये सर्वकार्यार्थसिद्धये विष्णुर्विष्णु तथा विष्णु सर्वं विष्णुमयं जगत् श्रीहरिमन्दिरे नित्यं श्रीहरिमेतनो तथा श्रीहरिरस्ति सर्वत्र सर्वं हरिमयं जगत् श्री विष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणो द्वितीये परार्धे श्री श्वेतवाराह कल्पे सप्तमे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे भूर्लोके भारतवर्षे भरतखण्डे जम्बुद्वीपे आर्यावर्ते एकदेशे गुर्जरप्रदेशे सूरराष्ट्रप्रदेशान्तर्गत अस्यां सुतामपूर्यां तीर्थक्षेत्रे हरिहरसम्पुटितप्रदेशे
अस्याम यज्ञशालायाम इह स्थले 81 अधिक 2 वर्षे रवि उत्तरायणे क्रोधी नाम संवत्सरे मासानाम उत्तमे रवि उत्तरायणे वसंत ऋतौ मासोत्तमे मासे पुण्य पवित्र मासे शुभे मधुमासे शुक्ल पक्षे प्रथम पक्षे प्रतिपत्तिथौ तथा च अद्य दिवसे आदित्यवासरे रेवती दिवस नक्षत्रे ऐन्द्रयोगे भवकरणे मीन राशि स्थिते चंद्रे तथा च मीने सूर्ये वृषभे देवगुरौ शेषेषु ग्रहेषु यथा यथं राशिस्थान स्थितेषु सत्सु एवं ग्रह गुणगण विशेषेण विशिष्टायां शुभपुण्यतिथौ मम आत्मनः श्रुति स्मृति वेदोक्त पुराणोक्त फल प्राप्त्यर्थं मुख्यत्वेन गोत्रोच्चारः अहं नाख्यः मम सुतस्य દીકરાનું નામ લેવાનું મમ અસ્ય ચિરંજીવી રાઘવ ઇત્યસ્ય યજ્ઞોપવીત સંસ્કાર કર્મણિ ઉપનયન કર્મ અધિકારાર્થમ તથા ચ દ્વિજત્વ સિદ્ધ્યર્થમ વેદાધ્યયન અધિકારાર્થમ ઉપનયનાખ્ય કર્મ अहम करिष्ये तन्मे मनः शिव संकल्पमस्तु संस्कार्य पटुम तम त्रीन संख्यकान प्राजापत्यान रजत प्रत्याम्नाय द्वारा अहम आचरिष्ये पहला बनने ने चंदन कर ओम ब्रह्म जगनानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवह सबुध्न्या उपमा अस्य विष्टाः शतश्च जोनिम शतश्च विवः वासो पवित्रमसि शतधारं वसोः पवित्रमसि सहस्रधारं सुप्व कामदुक्षाः कार्तिक वसु છે पुनर्जलमादाय तदङ्गत्यादिग्रक्षणं कलसाराधनं गणपतिपूजनम् उपनयनसंस्कारपूर्वकविहितकर्ममहं करिष्ये वामहस्ते सर्षभान् गृहीत्वा ॐ रक्षोहणं वलगहनं वैष्णवीमिदमहन्तं वलगमुद्गिरामिजं मे नाना पर्वतासो व्रजहर्ये भरवन्तु देवाः भूर्भुवः स्वः उत्तरे हनुमते नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि प्रार्थयेत पुञ्जोपरि कलशं संस्थाप्य हस्ते जलमादाय ॐ तत्त्वाजामित्यस्य सुनसे परुषिः त्रिष्टुप् छन्दः वरुणो देवता वरुण आवाहने विनियोगः हस्ते गन्धाक्षतं पुष्पं गृहीत्वा ॐ तत्त्वाजा भवत ॐ भूर्भुवस्व वरुणाय नमः गन्धाक्षतपुष्पाणि समर्पयामि ॐ पूर्वे ऋग्वेदाय नमः ऋग्वेदं पूजयामि ॐ दक्षिणे यजुर्वेदाय नमः यजुर्वेदं पूजयामि ॐ पश्चिमे सामवेदाय नमः सामवेदं पूजयामि नमाश्रिता मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृता क्षौतु सागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग
ऋग्वेदो यजुर्वेद सामवेदो यथर्वणः गङ्गेश्च सहिता सर्वे कलशाम्बु समाश्रितः अत्र गायत्री सावित्री शान्तिपुष्टिकरी तथा आयान्तु देवपूजार्थं दुरितक्षयकारक गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु ब्रह्माण्डोदरतीर्थ सत्येन मे देव तीर्थं देहि दिवाकर तीर्थं देहि दिवाकर अंकुशमुद्रया सूर्यमण्डलात् सर्वाणि तीर्थान्यावाह्य आवाह्य नमः ॐ वं वरुणाय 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 नमः न पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपदे पवित्रपूतस्य जत्कामः पुने तच्छकेयम् पुण्डरीकाक्षः पुनातु पुनातु माम् हस्ते गन्धाक्षतं पुष्पं गृहीत्वा दीपपूजनम् ॐ चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत ॐ भूर्भुवस्वः दीपस्तदेवताभ्यो नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि अथ सूर्यपूजनम् नमस्कारान् समर्पयामि पुनः हस्ते गन्धाक्षतपुष्पाणि गृहीत्वा घण्टानादं कुर्यात् ॐ सुपर्णोऽसि गरुत्मान् श्रीवृते शिरो गायत्रं चक्षुबृहद्रथन्तरे पक्षो सोम आत्मा छन्दागुस्यङ्गानि जजुगुखीनाम् सामते तनुर्वामदेव्यं जग्नाजग्नीयं पुच्छन्दिष्ण्याः सफाः सुपर्णोऽसि गरुत्मान् दिवं गच्छस्वः पत ॐ भूर्भुवः स्वः घण्टस्थदेवताभ्यो नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि प्रार्थयेत आगमार्थं तु देवानां गमनार्थं तु रक्षसाम् घण्टानाद प्रकुर्वीत पश्चात् घण्टां प्रपूजयेत् ॐ भूर्भुवस्व घण्टस्थदेवताभ्यो नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि जोजान्विन्द्रते हरि पुष्पम् ओकदीः प्रतिमोदकं भुक्पवतीः प्रसूवरीः अश्वा इव सदिद्वरिर्विरुधः पार इष्णवः सिद्धिबुद्धि सहित महागणपतये नमः पुष्पं समर्पयामि पुष्पमालिकाम् प्रवाल तुलसीदलमालिकाभिः स्वां पूजयामि जगदीश्वर मे प्रसीद पुष्पमालिकां समर्पयामि सौभाग्यद्रव्ययुक्तं पुष्पम् ॐ अहिरिव भोगैः पर्जेति बाहुञ्जाया हेतिं परिबाधमानः हस्तग्नो विश्वावयुनानि विद्वान् पुमान् पुमाकुसं परिपातु विश्वतः सौभाग्यद्रव्ययुक्तं पुष्पं समर्पयामि हस्ते जलमादाय सितायन्धोर्वामः देवानामसि वह्नितमग्गो सस्नितमं पृष्टितमं देवहूतमं चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत गणपतये नमः धेनुमुद्रया अमृतीकृत्य ग्रासमुद्राः प्रदर्श्य ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ भूर्भुवः स्वः सिद्धिबुद्धि सहित महागणपतये नमः नैवेद्यं निवेदयामि आचमनीयं समर्पयामि करोद्वर्तनार्थे गन्धं समर्पयामि हस्तदक्षिणा सहितं समर्पयामि
प्रार्थयेत त्वामोकदे सोमो राजा विद्वान्यक्ष्मादमुच्यत ॐ भूर्भुवस्वः रुद्रेभ्यो नमः गन्धं समर्पयामि अक्षन्नमी मदन्तजवप्रिया अधोघता हस्तोघतस्वभानवो विप्रानविष्ठयामति जोजान्विन्द्रते हरि ॐ भूर्भुवस्वः रुद्रेभ्यो नमः अक्षतान् समर्पयामि ॐ ओखधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अस्मा इव सदिद्वरिर्विरुधः पारैष्णवः पुष्पं समर्पयामि पुष्पमालिकां माद्या वा पृथिवी अभिशोचरितुमान्तरिक्षमं वनस्पतिन्न पुष्पमालिकां समर्पयामि भूतलस्य जद्वैश्यः पदव्याङ्गुशूद्रो अजायत ॐ भूर्भुवस्वः रुद्रेभ्यो नमः धूपम् आग्रापयामि ॐ चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुष्टप्राणस्तमुखादग्निरजायत ॐ भूर्भुवस्वः रुद्रेभ्यो नमः दीपं दर्शयामि दर्शयामि अथ नैवेद्यम् ॐ नमः शिवाय मूलमन्त्रेण सम्प्रोक्ष्य धेनुमुद्रया अमृतीकृत्य व्यासमुद्राः प्रदर्श्य ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा समर्पयामि आचमनीयं समर्पयामि करोद्वर्तनार्थे गन्धं समर्पयामि हस्ते जलमादाय रुद्रेभ्यो नमः असितगिरिसमं स्यात् कज्जलं सिन्धुपा कुशकसां शुभ्रं कपालं गुणं शङ्खं चक्रमधारविन्दयुगलम् भाव्यम् उतामृतत्वस्येषानो जदन्नेनातिरोहति ॐ भूर्भुवस्व भगवत्यै नमः आसनार्थे अक्षतान् समर्पयामि अथ पाद्यम् स्यामृतं दिवि ॐ भूर्भुवस्वः भगवत्यै नमः पादयोः पाद्यं समर्पयामि अर्घ्यम् ॐ त्रिपादो दूर्ध्व उदयत्पुरुषः पादोऽस्येह भवत् पुनः ततो विग्वं व्यग्रामत्सासनानशने अभि ॐ भूर्भुवस्वः भगवत्यै नमः अर्घ्यं समर्पयामि आचमनीयम् ॐ ततो विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः ॐ भूर्भुवस्वः भगवत्यै नमः आचमनीयम् समर्पयामि स्नानम् ॐ तस्माज्जगनात् सर्वभूतः संवृतं बृहदाज्यम् पशुंस्तांशग्रे वायव्यानारण्या ग्राम्याश्च जे ॐ भूर्भुवस्वः भगवत्यै नमः स्नानम् समर्पयामि अथ पयः स्नानम् ॐ पयः पृथिव्यां दिव्यां पय ओघदिखुपयो दिव्यन्तरिक्षे पयोधाः भूर्भुवस्वः भगवत्यै नमः पयः स्नानेन स्नपयामि वयः स्नानान्ते शुद्धोदकस्नानेन स्नपयामि शुद्धोदकस्नानान्ते शुद्धजल आचमनीयं समर्पयामि दधि स्नानम् ॐ दधि क्रावणो नो रश्वस्य वाजिनः सुरभिनो मुखात् कर्ण प्रण आयु गुखितारिघत भूर्भुवस्वः
भगवत्यै नमः दधिस्नानेन स्नपयामि दधिस्नानान्ते शुद्धो पिबत वसां वसा पावानः पिबतान्तरिक्षस्य हविरसि स्वाहा दिशः प्रदिश आदिशो विदिश उद्दिशो दिव्यः स्वाहा ॐ भूर्भुवः स्वः भगवत्यै नमः घृतस्नानं समर्पयामि घृतस्नानान्ते शुद्धोदकस्नानेन स्नपयामि शुद्धोदकस्नानान्ते शुद्धजल आचमनीयं समर्पयामि अथ मधुस्नानम् ॐ मधुवातारेतायते मधुक्षरन्ति सिन्धवः माद्वीर्णः सन्तो गदीः मधुनक्तमुदोकसो मधुमत्पार्थिवक्तो रजः मधुद्योरस्तु नः पिता मधुर्मान्नो वनस्पतिर्मधुर्माम् अस्तु सूर्यः माद्भिर्गावो भवन्तु नः ॐ भूर्भुवः स्वः भगवत्यै नमः मधुस्नानं समर्पयामि योनिरिन्द्राय त्वा जुष्टतमम् ॐ भूर्भुवः स्वः भगवत्यै नमः शर्करास्नानं समर्पयामि शर्करास्नानान्ते शुद्धोदकस्नानेन स्नपयामि शुद्धोदकस्नानान्ते शुद्धजल आचमनीयं समर्पयामि पञ्चामृतस्नानं पयोदधिघृतं चैव मधु च शर्करान्वितं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यताम् ॐ भूर्भुवः स्वः भगवत्यै नमः मिलितपञ्चामृतस्नानं समर्पयामि मिलितपञ्चामृतस्नानान्ते शुद्धोदकस्नानेन स्नपयामि शुद्धोदकस्नानान्ते शुद्धजल आचमनिधीरस्य अग्निरीडीडितः ॐ भूर्भुवः स्वः भगवत्यै नमः गन्धोदकस्नानं समर्पयामि गन्धोदकस्नानान्ते शुद्धोदकस्नानेन स्नपयामि शुद्धोदकस्नानान्ते शुद्धजल आचमनीयं समर्पयामि अथ उद्वर्तनस्नानम् ॐ अग्गोऽसु सुनाते अग्गोऽसुः प्रजतां परुगा परुः गन्धस्ते सोममवतु मदाय रसो अच्युतः निखङ्गिणः ते काकुसहस्रयोजने वदन्वानि तन्मसि ॐ भूर्भुवः स्वः भगवत्यै नमः तीर्थोदकस्नानं समर्पयामि तीर्थोदकस्नानान्ते केवल आचमनीयं समर्पयामि गृहीत्वा उत्तरे त्यक्त्वा हस्तं प्रक्षाल्य प्रक्षाल्य जय श्री कृष्ण ચિરંજીવી આપણી ભવ્ય અને દિવ્ય યજ્ઞશાળામાં પરમ પૂજ્ય જિજ્ઞેશ દાદા ઉપસ્થિત થયા છે. આપણે સૌ પ્રેમથી અને ભાવથી એમનું સ્વાગત કરીએ. બ્રહ્મર્ષિ નડિયાદ પાઠશાળાથી શ્રી અમૃતલાલ ભોગાયતા ગુરુજી પણ આપણી વચ્ચે ઉપસ્થિત થયા છે અને એમ શ્યામભાઈને નિમંત્રણને આમાન આપીને બધા પ્રહલાદભાઈ ભોગાયતા જ અહીંયા ઉપસ્થિત થયા છે. ભાણવડથી પિયુષભાઈ જે એમના સહપાઠી છે, એમ અનેક ભૂદેવો, આચાર્યો, વિદ્વત બ્રાહ્મણો સૌ ઉપસ્થિત થયા છે. ઠાકર પરિવાર આપ સૌનું પ્રેમથી સ્વાગત કરે છે, આપ સૌનું સત્કાર કરે છે. પૂજ્ય અમારા સૌના ગુરુજી બિપિન ગુરુજી પણ અહીંયા આમ તો દરરોજ હાજરી લગાવે છે, પણ આજ ઉપસ્થિત થયા છે તો અમે આ યજ્ઞોપવિત નિમિત્તે આપના ચરણોમાં પણ પ્રણામ કરીએ છીએ. यस्याभिरण्यं विन्देयं गामश्वं पुरुषानः देवी जुषताम् आं सोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोस्तबिल्वः तस्य फला
फलानि तपसानुदन्तो मायान्तरायश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽसु राष्ट्रेऽस्मिन् कृत्यं वृद्धिं ददातु मे शुद्धिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वां निर्णद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपहवये श्रियम् मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीसेतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातलिता वस मे गृहे देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आद्रां यः करणीं यष्टिं सुवर्णा हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आवह जातवेदो लक्ष्मीमनपगान्वः सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे ॐ भूर्भुवस्वः भगवत्यै नमः अभिषेकस्नानं समर्पयामि भास्वान् काश्यपगोत्रजोरुणरुचि षट्त्रिंस्तो दशसो मनो गुरुशशि भौमेषु मित्रं सदा नो गीता गोमय गोसुतोर्गुणदे गंगाधरो गौतमं गायत्री गरुडो गदाधर गया गंभीर गोदावरी गांधर्व गृह गोप गोकुलधर कुर्यात् बटोर्मङ्गलम् भास्वान् काश्यप गोत्रजो ऋणरुचि यसिंहरा भौमे सुमित्रं सदा शुक्रो मन्दरिपुकलिङ्गजनित स्वाग्नीश्वरो मध्ये वर्तुलपूर्वदिङ्दिनकर कुर्यात् बटोर्मङ्गलम् माया ममता कल्याणमत्युज्ज्वलम् योगेशार्य पिता महास्य च भवे त्वं प्रेम पात्रं चिरम् श्यामार्यः शुकसंहितां च निजवत् त्वय्यादरात् कल्पयेत् माता जेतलसंनिता च दिशतात् पुष्टिं त्वयि माता च दिशतात् आम्यहं सरस्वती नमस्तुभ्यं तुर्ये ब्रह्मरूपिणी ततः आचार्य अन्तर्पटं निशार्य कुमारे आचार्य पादौ त्वय्यादृता जायता सेवेत ते सन्निधिं शुभकामना शुभकरी आया ममता मयि दिशतु ते
કલ્યાણમત્યુ ચિરમ શ્યામાર્ય શુક સંહિતામ ચ નિજવત વ્યાદારતાત કલ્પયે માતા જેતલ સંમિતા ચ દિશતા વાત્સલ્ય વૃષ્ટિમ ત્વયી શ્રીમદ્ રાઘવ સદ્ગુણોજ્જવલ કથા જય હો. પાથેયમાસ્તાં તવ શ્રી ગોપાલ કથામૃતમ ચ વિપદાસ્તુ તે કર્મા કર્મ વિનિર્ણયે ચ મહતાં વૃત્તમ માતા જેતલ સંમિતા ચ દિશતા વાત્સલ્ય વૃષ્ટિમ ત્વયી કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદના રાધે ગોવિંદ ગોવિંદ ગોપાલ નંદના કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ રાધે ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ રાધે ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ યશોદા કોલાલ મેરો યશોદા કોલાલ યશોદા કોલાલ મેરો યશોદા કોલાલ યશોદા કોલાલ મેરો યશોદા કોલાલ નંદજી કોલાલ મેરો નંદજી કોલાલ નંદજી કોલાલ નંદજી કોલાલ નંદજી કોલાલ મેરો નંદજી કોલાલ કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદના રાધે ગોવિંદ ગોવિંદ ગોપાલ નંદના કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ રાધે ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદના કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ રાધે ગોવિંદ ગોવિંદ ગોપાલ નંદ નંદજી કોલાલ મેરો નંદજી કોલાલ કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદના રાધે ગોવિંદ ગોવિંદ ગોપાલ ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદના રાધે ગોવિંદ ગોવિંદ ગોપાલ નંદના કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ રાધે ગોવિંદ ગોવિંદ ગોપાલ નંદલાલ કૃષ્ણ ગોવિંદ ગોવિંદ ગોપાલ નંદન તમારી જય જય હો ગુરુદેવ તમારી જય જય હો સદગુરુ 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 તમારી જય જય હો ગુરુદેવ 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 તમારી જય જય હો સદગુરુ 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 તમારી જય જય હો સીતારામ જય સીતારામ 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 સીતારામ જય સીતારામ
સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ સીતારામ જય સીતારામ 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 જય સીતારામ સીતારામ જય જય સીતારામ સીતારામ જય સીતારામ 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 જય જય સીતારામ સીતારામ શ્રી ગાયત્રી માત કી જય અમારો ધન રાધા શ્રી રાધા શ્રી રાધા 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 પરમ ધન રાધા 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 પરમ ધન રાધા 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 વૃષભાનું દુલારી રાધા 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 વૃષભાનુ નલી રાધા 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 અમારો ધન રાધા શ્રી રાધા શ્રી રાધા શ્રી રાધે જય જય રાધે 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 જય રાધે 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 શ્રી રાધે શ્રી રાધે જય રાધે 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 શ્રી રાધે શ્રી રાધે જય જય રાધે શ્રી રાધે જય જય રાધે શ્રી રાધે જય જય રાધે શ્રી રાધે જય રાધે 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 શ્રી રાધે શ્રી રાધે જય રાધે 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 જય રાધે શ્રી રાધે જય રાધે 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 શ્રી રાધે શ્રી રાધે જય રાધે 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 જય રાધે શ્રી રાધે જય જય રાધે શ્રી રાધે જય જય રાધે શ્રી રાધે જય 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 રાધે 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 જય રાધે શ્રી રાધે જય રાધે જય રાધે રાધે રાધે